यजमानस्य व्रतफलविलाससिद्धौ मददुर्गामन्त्रेण पञ्चाधिपत्येन आर्य साकल्य सविधहोमे विनियोगः ध्यानम्। चक्रं कृपाणः त्रिशिखमधिकरे रथवहन्ते त्रिनेत्रा सिंहास्कन्धाधिरूढा त्रिभुवनमखिला तेजसा पूरयन्ति ध्याये तदुर्गाव्ययाभ्यः तिरथपरिवृता सेविता सिद्धगामी। ॐ मा जय दुर्गाय राजराज श्री जय दुर्गाय दुर्गे ध्याय विश्वांजलि समर्पयामि। ॐ प्रतिष्ठपरशे समेसे भयमने समुपस्थितौ चविशिष्यमशक्य ॐ दुर्गे भगवती समय स्वाहा। ॐ दुष्टपरशे भयमने समुपस्थितौ चविशिष्यमशक्य ॐ दुर्गे भगवती समय स्वाहा। ॐ दुष्टपरशे भयमने समुपस्थितौ चविशिष्यमशक्य ॐ दुर्गे भगवती समय स्वाहा। ॐ दुष्टपरशे भयमने समुपस्थितौ चविशिष्यमशक्य।